बालमोदिनी कथा। रक्षिष्यति सः। कदाचित् कश्चन तरुणः पितरम् अवदत्, पितः, कष्टकर्याम् अपि स्थित्यां धैर्यच्युतिः यथा न भवेत् तथा जीवनं करणीयम् इति इच्छा मम। तदर्थमहं किं कुर्याम् इति। तदर्थम् अस्ति कश्चन मार्गः। तदर्थं त्वया अरण्यं प्रति आगन्तव्यं भवेत् मया सह। तत्र घोररात्रौ वस्त्रपट्टिकया तव नेत्रयोः बन्धनं विधाय प्रतिगमिष्यामि अहम्। सूर्योदयपर्यन्तं त्वया तत्रैव स्थातव्यम्। शैत्यं बाधेत, क्रूरजन्तूनां गर्जनं श्रूयेत, महावायुः त्वां पीडयेत्, तथापि त्वया धैर्येण एव स्थातव्यम्। किं त्वम् एतत् कर्तुं शक्नुयात्? इति अपृच्छत् पिता। क्षणं विरम्य पुत्रः अवदत्, आम्, अहं सज्जः। एका एव खलु रात्रिः यापनीया मया? तदहम् अवश्यं करिष्यामि इति। अनन्तरदिने रात्रौ पिता पुत्रम् अरण्यम् अनयत्। अरण्ये घोरान्धकारः। कस्यचित् वृक्षस्य अधः पुत्रम् उपवेश्य वस्त्रेण तदीये नेत्रे बद्ध्वा, केनापि कारणेन त्वया प्रातःकालात् पूर्वं वस्त्रबन्धनं न अपनेतव्यम्। अपनीतं चेत् त्वम् अनुत्तीर्णः इव इति उक्त्वा निर्गतवान्। पुत्रः वृक्षस्य अधः धैर्येण उपाविशत्। घण्टाः अतीताः। कुतश्चित् शृगालरवः श्रुतः। अन्यतः व्याघ्रगर्जनं श्रुतम्। महत् शैत्यम् अबाधत। वायुः वेगेन अवात्। मधुमक्षिकानां सञ्चारः समीपे एव अनुभूतः। सर्पः पार्श्वे एव सञ्चरति इत्यपि अनुभवः प्राप्तः। प्रतिक्षणं भीतिः। कुतः कः अपायः आगच्छेत् इति न ज्ञायते इति चिन्ता। तथापि कथमपि धैर्यं धृत्वा मौनेन उपाविशत् पुत्रः। अन्ते कथमपि सा कराळा रात्रिः अपगता। सूर्यकिरणानां स्पर्शस्य अनुभवं प्राप्य पुत्रः सन्तोषेण वस्त्रपट्टिकाम् अपनीतवान्। आश्चर्यं नाम ततः अनतिदूरे एव पिता उपविष्टवान् आसीत्। पितुः रक्ते नेत्रे एव सूचयतः स्म। तेन आरात्रि निद्रा न कृता इति। पुत्रं प्रीत्या दृढतया आलिङ्ग्य पिता अवदत्, वत्स, त्वं मम परीक्षायाम् उत्तीर्णः। अहम् अत्र अस्मि इति त्वया न ज्ञातम् आसीत्। तथापि आरात्रि अहं त्वया सह आसम् एव तव रक्षणाय। तथापि प्रायः त्वम् अचिन्तयः अहम् एकाकी अस्मि इति। जीवने कोऽपि कदाचिदपि न एकाकी। भगवान् सर्वदा तेन सह तिष्ठति एव। तत् अजानन्तः वयं चिन्तयामः अहम् एकाकी इति। भगवान् सदा त्वया सह तिष्ठति इत्येतत् स्मर। तत् स्मरणं त्वयि अपूर्वं धैर्यं पूरयिष्यति। तदेव कष्टकाले त्वां तारयिष्यति इति।